हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्याः सुमनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननम्। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तन्नमामि गजाननम्। दौर्भियुक्ता चतुर्भिः स्फटिकमणिमयीं अक्षमालां दधाना दोर्भियुक्ता चतुर्भिः स्फटिकमणिमयीं अक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दु शङ्खस्फटिकमणिनिभा भासमाना समाना भासा कुन्देन्दु शङ्ख स्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना कूजन्तं राम रामेति मधुरं मधुराक्षरं कूजन्तं राम रामेति मधुरं मधुराक्षरं आरुह्य कविता शाखाम् वन्दे वाल्मीकि कोकिलम् आरुह्य कविता शाखाम् वन्दे वाल्मीकि कोकिलम् वाल्मीकेर्मुनिसिंहस्य कविता वनचारिणः वाल्मीकेर्मुनिसिंहस्य कविता वनचारिणः शृण्वन् रामकथानादम् यो न याति परां गतिम् शृण्वन् रामकथानादम् को न याति परां गतिम् यः पिबन् सततं राम चरितामृतसागरम् यः पिबन् सततं राम। चरितामृतसागरम्। चरितामृतसागरम्। अतृप्तस्तं मुनिं वन्दे। अतृप्तस्तं मुनिं वन्दे। प्राचेतसमकल्मषम्। प्राचेतसमकल्मषम्। अतृप्तस्तं मुनिं वन्दे। अतृप्तस्तं मुनिं वन्दे। प्राचेतसमकल्मषम्। प्राचेतसमकल्मषम्। गोष्पदीकृतवाराशिम्। गोष्पदीकृतवाराशिम्। मशकीकृतराक्षसम्। मशकीकृतराक्षसम्। गोष्पदीकृतवाराशिम्। गोष्पदीकृतवाराशिम्। मशकीकृतराक्षसम्। मशकीकृतराक्षसम्। रामायण महामाला। रामायण महामाला। रत्नं वन्दे अनिलात्मजम्। रत्नं वन्दे अनिलात्मजम्। रामायण महामाला। रामायण महामाला। रत्नं वन्दे अनिलात्मजम्। रत्नं वन्दे अनिलात्मजम्। अञ्जनानन्दनं वीरम्। अञ्जनानन्दनं वीरम्। जानकी शोकनाशनम्। जानकी शोकनाशनम्। अञ्जनानन्दनं वीरम्। अञ्जनानन्दनं वीरम्। जानकी शोकनाशनम्। जानकी शोकनाशनम्। कपीशमक्षहन्तारम्। कपीशमक्षहन्तारम्। वन्दे लङ्काभयङ्करम्। वन्दे लङ्काभयङ्करम्। कपीशमक्षहन्तारम्। कपीशमक्षहन्तारम्। वन्दे लङ्काभयङ्करम्। वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धो सलिलं सलीलम्। उल्लङ्घ्य सिन्धो सलिलं सलीलम्। यशोकवह्निं जनकात्मजायाः। यशोकवह्निं जनकात्मजायाः। उल्लङ्घ्य सिन्धो सलिलं सलीलम्। उल्लङ्घ्य सिन्धो सलिलं सलीलम्। यशोकवह्निं जनकात्मजायाः। यशोकवह्निं जनकात्मजायाः। आदाय तेनैव ददाह लङ्काम्। आदाय तेनैव ददाह लङ्काम्। नमामि तं प्राञ्जलिराञ्जनेयम्। नमामि तं प्राञ्जलिराञ्जनेयम्। आदाय तेनैव ददाह लङ्काम्। आदाय तेनैव ददाह लङ्काम्। नमामि तं प्राञ्जलिराञ्जनेयम्। नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननम्। आञ्जनेयमतिपाटलाननम्। काञ्चनाद्रिकमनीय विग्रहम्। काञ्चनाद्रिकमनीय विग्रहम्। आञ्जनेयमतिपाटलाननम्। आञ्जनेयमतिपाटलाननम्। काञ्चनाद्रिकमनीय विग्रहम्। काञ्चनाद्रिकमनीय विग्रहम्। पारिजाततरुमूलवासिनम्। पारिजाततरुमूलवासिनम्। भावयामि पवमाननन्दनम्। भावयामि पवमाननन्दनम्। पारिजाततरुमूलवासिनम्। पारिजाततरुमूलवासिनम्। भावयामि पवमाननन्दनम्। भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनम्। यत्र यत्र रघुनाथकीर्तनम्। तत्र तत्र कृतमस्तकाञ्जलिम्। तत्र तत्र कृतमस्तकाञ्जलिम्। यत्र यत्र रघुनाथकीर्तनम्। यत्र यत्र रघुनाथकीर्तनम्। तत्र तत्र कृतमस्तकाञ्जलिम्। तत्र तत्र कृतमस्तकाञ्जलिम्। बाष्पवारि परिपूर्णलोचनम्। बाष्पवारि परिपूर्णलोचनम्। मारुतिं नमत राक्षसान्तकम्। मारुतिं नमत राक्षसान्तकम्। बाष्पवारि परिपूर्णलोचनम्। बाष्पवारि परिपूर्णलोचनम्। मारुतिं नमत राक्षसान्तकम्। मारुतिं नमत राक्षसान्तकम्। राक्षसान्तकम्। मनोजवं मारुततुल्यवेगम्। मनोजवं मारुततुल्यवेगम्। जितेन्द्रियं बुद्धिमतां वरिष्ठम्। जितेन्द्रियं बुद्धिमतां वरिष्ठम्। मनोजवं मारुततुल्यवेगम्। मनोजवं मारुततुल्यवेगम्। जितेन्द्रियं बुद्धिमतां वरिष्ठम्। जितेन्द्रियं बुद्धिमतां वरिष्ठम्। वातात्मजं वानरयूथमुख्यम्। वातात्मजं वानरयूथमुख्यम्। श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। वातात्मजं वानरयूथमुख्यम्। वातात्मजं वानरयूथमुख्यम्। श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। यः कर्णाञ्जलि सम्पुटैरहरहः। यः कर्णाञ्जलि सम्पुटैरहरहः। सम्यक् पिबत्यादरात्। सम्यक् पिबत्यादरात्। यः कर्णाञ्जलि सम्पुटैरहरहः। यः कर्णाञ्जलि सम्पुटैरहरहः। सम्यक् पिबत्यादरात्। सम्यक् पिबत्यादरात्। वाल्मीकेर्वदनारविन्दगलितम्। वाल्मीकेर्वदनारविन्दगलितम्। रामायणाख्यं मधु। रामायणाख्यं मधु। वाल्मीकेर्वदनारविन्दगलितम्। वाल्मीकेर्वदनारविन्दगलितम्। रामायणाख्यं मधु। रामायणाख्यं मधु। जन्मव्याधिजरा विपत्तिमरणैर्। जन्मव्याधिजरा विपत्तिमरणैर्। अत्यन्तसोपद्रवम्। अत्यन्तसोपद्रवम्। जन्मव्याधिजरा विपत्तिमरणैः। जन्मव्याधिजरा विपत्तिमरणैः। अत्यन्तसोपद्रवम्। अत्यन्तसोपद्रवम्। जन्मव्याधिजरा विपत्तिमरणैः। जन्मव्याधिजरा विपत्तिमरणैः। अत्यन्तसोपद्रवम्। अत्यन्तसोपद्रवम्। संसारं स विहाय गच्छति पुमान्। संसारं स विहाय गच्छति पुमान्। विष्णोः पदं शाश्वतम्। विष्णोः पदं शाश्वतम्। संसारं स विहाय गच्छति पुमान्। संसारं स विहाय गच्छति पुमान्। विष्णोः पदं शाश्वतम्। विष्णोः पदं शाश्वतम्। तदुपगत समास। तदुपगत समास। सन्धियोगम्। सन्धियोगम्। सममधुरोप। सममधुरोप। नतार्थवाक्यबद्धम्। नतार्थवाक्यबद्धम्। तदुपगत समास सन्धियोगम्। तदुपगत समास सन्धियोगम्। सममधुरोपनतार्थवाक्यबद्धम्। सममधुरोपनतार्थवाक्यबद्धम्। रघुवरचरितं मुनिप्रणीतम्। रघुवरचरितं मुनिप्रणीतम्। दशशिरसश्च वधं निशामयध्वम्। दशशिरसश्च वधं निशामयध्वम्। रघुवरचरितं मुनिप्रणीतम्। रघुवरचरितं मुनिप्रणीतम्। दशशिरसश्च वधं निशामयध्वम्। दशशिरसश्च वधं निशामयध्वम्। वाल्मीकिगिरिसम्भूत। वाल्मीकिगिरिसम्भूत। रामसागरगामिनी। रामसागरगामिनी। वाल्मीकिगिरिसम्भूत। वाल्मीकिगिरिसम्भूत। रामसागरगामिनी। रामसागरगामिनी। पुनातु भुवनं पुण्या। पुनातु भुवनं पुण्या। रामायण महानदी। रामायण महानदी। पुनातु भुवनं पुण्या। पुनातु भुवनं पुण्या। रामायण महानदी। रामायण महानदी। श्लोकसारसमाकीर्णम्। श्लोकसारसमाकीर्णम्। सर्गकल्लोलसङ्कुलम्। सर्गकल्लोलसङ्कुलम्। श्लोकसारसमाकीर्णम्। श्लोकसारसमाकीर्णम्। सर्गकल्लोलसङ्कुलम्। सर्गकल्लोलसङ्कुलम्। उत्सर्गकल्लोलसङ्कुलम्। काण्डग्राहमहामीनम्। काण्डग्राहमहामीनम्। वन्दे रामायणार्णवम्। वन्दे रामायणार्णवम्। काण्डग्राहमहामीनम्। काण्डग्राहमहामीनम्। वन्दे रामायणार्णवम्। वन्दे रामायणार्णवम्। वेदवेद्ये परे पुंसि। वेदवेद्ये परे पुंसि। जाते दशरथात्मजे। जाते दशरथात्मजे। वेदवेद्ये परे पुंसि। वेदवेद्ये परे पुंसि। जाते दशरथात्मजे। जाते दशरथात्मजे। वेदप्राचेतसादासीत्। वेदप्राचेतसादासीत्। साक्षाद् रामायणात्मना। साक्षाद् रामायणात्मना। वेदप्राचेतसादासीत्। वेदप्राचेतसादासीत्। साक्षाद् रामायणात्मना। साक्षाद् रामायणात्मना। वैदेही सहितं सुरद्रुमतले। वैदेही सहितं सुरद्रुमतले। हैमे महामण्डपे। हैमे महामण्डपे। वैदेही सहितं सुरद्रुमतले। वैदेही सहितं सुरद्रुमतले। हैमे महामण्डपे। हैमे महामण्डपे। मध्ये पुष्पकमासने मणिमये। मध्ये पुष्पकमासने मणिमये। वीरासने सुस्थितम्। वीरासने सुस्थितम्। मध्ये पुष्पकमासने मणिमये। मध्ये पुष्पकमासने मणिमये। वीरासने सुस्थितम्। वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते। अग्रे वाचयति प्रभञ्जनसुते। तत्त्वं मुनिभ्यः परम्। तत्त्वं मुनिभ्यः परम्। अग्रे वाचयति प्रभञ्जनसुते। अग्रे वाचयति प्रभञ्जनसुते। तत्त्वं मुनिभ्यः परम्। तत्त्वं मुनिभ्यः परम्। व्याख्यान्तं भरताभिविः परिवृतः। व्याख्यान्तं भरताभिविः परिवृतः। रामं भजे श्यामळम्। रामं भजे श्यामळम्। व्याख्यान्तं भरतादिभिः परिवृतम्। व्याख्यान्तं भरतादिभिः परिवृतम्। रामं भजे श्यामळम्। रामं भजे श्यामळम्। वामे भूमिसुता पुरश्च हनुमान्। वामे भूमिसुता पुरश्च हनुमान्। पश्चात् सुमित्रासुतः। पश्चात् सुमित्रासुतः। वामे भूमिसुता पुरश्च हनुमान्। वामे भूमिसुता पुरश्च हनुमान्। पश्चात् सुमित्रासुतः। पश्चात् सुमित्रासुतः। शत्रुघ्नो भरतश्च पार्श्वदलयोर्। शत्रुघ्नो भरतश्च पार्श्वदलयोर्। वाय्वादिकोणेषु च। वाय्वादिकोणेषु च। शत्रुघ्नो भरतश्च पार्श्वदलयोर्। शत्रुघ्नो भरतश्च पार्श्वदलयोर्। वाय्वादिकोणेषु च। वाय्वादिकोणेषु च। सुग्रीवश्च विभीषणश्च युवराट्। सुग्रीवश्च विभीषणश्च युवराट्। तारासुतो जाम्बवान्। तारासुतो जाम्बवान्। सुग्रीवश्च विभीषणश्च युवराट्। सुग्रीवश्च विभीषणश्च युवराट्। तारासुतो जाम्बवान्। तारासुतो जाम्बवान्। मध्ये नीलसरोजकोमलरुचिम्। मध्ये नीलसरोजकोमलरुचिम्। रामं भजे श्यामलम्। रामं भजे श्यामलम्। मध्ये नीलसरोजकोमलरुचिम्। मध्ये नीलसरोजकोमलरुचिम्। रामं भजे श्यामलम्। रामं भजे श्यामलम्। नमो नमोऽस्तु रामाय स लक्ष्मणाय। नमोऽस्तु रामाय स लक्ष्मणाय। देवै च तस्यै जनकात्मजायै। देवै च तस्यै जनकात्मजायै। नमोऽस्तु रामाय स लक्ष्मणाय। नमोऽस्तु रामाय स लक्ष्मणाय। देवै च तस्यै जनकात्मजायै। देवै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो। नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो। नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं। जानकीकान्तस्मरणं। जय जय राम राम। जय जय राम राम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। वागीशाद्याः सुमनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्या स्युः तन्नमामि गजाननम्। दोर्भियुक्ता चतुर्भिः स्फटिकमणिमयीम् अक्षमालां ददानाम् हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण। भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामाला रत्नं वन्दे अनिलात्मजम्। अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धो सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीय विग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। यत्कर्णाञ्जलिसम्पुटैरहरहः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगणितं रामायणाख्यं मधु। जन्म व्याधिजरा विपत्तिमरणैः अत्यन्तसोपद्रवम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम्। तरुपगत समास सन्धियोगं सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वम्। वाल्मीकि गिरिसम्भूत रामसागरगामिनी पुनातु भुवनं पुण्य रामायण महानदी। श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवम्। वेद वेदे परे पुंसि जाते दशरथात्मजे वेद प्राचेतसादासीत् साक्षात् रामायणात्मना। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाजयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम्। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोर्वाय्वादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलम्। नमोऽस्तु रामाय सलक्ष्मणाय देवै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।